वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघुमंजूषायां सुबर्धवादे द्वितीयार्थ विचारः इति अंशमधिकृत्य पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति प्रकृतधात्वर्थ व्यापारजन्य फलाश्रयत्वम् इत्यादि रीत्या कर्मलक्षणम् उपपादितं पूर्वम्। इदानीं साध्यत्वं द्वितीयार्थः इति मीमांसकैरुक्तं। कर्म द्वितीयार्थः कर्मत्वशक्तिमान् इति किल पूर्वमुक्तम्। इदानीं साध्यत्वं द्वितीयार्थः इति मीमांसकमत विरोधः आगच्छति किल इत्युक्तौ तस्याः शङ्कायाः परिहारः, तस्य विरोधस्य परिहारः। दुहादयः अष्टौ परिगणिताः। तेषाम् उदाहरणानि दुह्याचुपच दण्ड गां पयः दोग्धि अकथितञ्च इति सूत्रेण कर्मसंज्ञा विधीयते। कर्मणि द्वितीया। तत्र द्वितीयायाः सम्बन्धार्थकत्वम् इति दीक्षितादीनां मतं। तन्मत विचारः। अन्तिमः अंशः अधिशींस्थासां कर्म। तत्र द्वितीयायाः कुत्र शक्तिः इति उपपादनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः। साध्यत्वे कर्मणि द्वितीयायाः अनुशासनात् साध्यत्वं द्वितीयार्थः इति मीमांसकैरुक्तं। तन्मतविचारः। सक्तून् जुहोति। तृतीयार्धे द्वितीया द्वितीयायाः करणत्वे लक्षणा इति तेषाम् आशयः। वस्तुतस्तु तृतीयार्धे द्वितीया तत्सत्यं, परन्तु करणत्वे लक्षणा इति यदुक्तं तत्तु नोचितं। कुतः? विभक्तौ न लक्षणा इति वृद्धव्यवहारः वर्तते। दुहादीनाम् एकव्यापारार्थकत्वं वा व्यापारद्वयार्थकत्वं वा इति। यदि एकव्यापारार्थकत्वं तर्हि तत्र कर्मसंज्ञा सम्पादनाय अकथितञ्च इति सूत्रम् आवश्यकम्। दुहादयः दुह् याच् पच् दण्ड इत्यादि रीत्या अष्टौ भाष्ये परिगणिताः। तेषाम् उदाहरणानि कानि इति विवेचनम्। कर्तुरीप्सिततमं कर्म। तेन सूत्रेण यत् विधीयते तत् प्रधानं कर्म। अकथितञ्च इति सूत्रेण विधीयमानम् अप्रधानं कर्म। अकथितञ्च इति सूत्रं षष्ठीबाधकम् इति दीक्षितादीनां मतं। तत्र विवेचनम्। अधिशींस्थासां कर्म इत्यादीनामपि शक्तिग्राहकत्वम् इति प्रतिपादनम्। साध्यत्वं द्वितीयार्थः इति पार्थसारथि प्रभृतयः मीमांसकाः। तन्मतविरोधः वैयाकरणानाम् आगच्छति किल इति आशङ्कते। मीमांसकानाम् अयम् आशयः। कर्तुरीप्सिततमं कर्म तथा युक्तञ्चानीप्सितम् इति अनुशासनद्वयं कर्मसंज्ञा विधायकम्। कर्तुः क्रियया ईप्सितं कारकं कर्मसंज्ञं भवति इति किल। कर्तुरीप्सिततमं कर्म तच्च ईप्सितं कर्तुः साध्यमेव भवति। देवदत्तः तण्डुलं पचति। देवदत्तेन तत् साध्यते। अतः कर्तुः क्रियया यत् ईप्सितं साध्यं विक्लित्यादि धात्वर्थ फलं
तदाश्रयत्वेन तण्डुलादि साध्यं भवति तस्य कर्म संज्ञा। यथा ईप्सितं क्रियया युज्यते साध्यात्मना तथा साध्यात्मनैव क्रियया युक्तम् अनीप्सितमपि कारकं कर्म संज्ञं भवति। केन सूत्रेण? तथा युक्तं च अनीप्सितम्। एवञ्च चैत्रः तण्डुलं भजति, एवं ग्रामं गच्छन् तृणं स्पृशति, उभयत्रापि साध्यत्वं द्वितीयार्थः इति तैः प्रतिपादितम्। साध्यत्वे कर्मणि कर्मणि द्वितीया इति द्वितीया विहिता वर्तते। अतः द्वितीयायाः साध्यत्वम् अर्थः। व्रीहीन् अवहन्ति साध्यत्वं द्वितीयार्थः। अवहननस्य धात्वर्थस्य भावनायां कथमन्वयः? करणत्वेन अन्वयः। अवहननेन व्रीहीन् भावयेत् इत्यर्थः तस्य। व्रीहीणां सिद्धत्वात् कथं तत्र साध्यत्वार्धिका द्वितीया इति प्रश्नः। तस्य समाधानमुच्यते। अवहननक्रियायाः उलूखलादीनि साधनानि वर्तन्ते, यद्यपि वर्तन्ते तथापि अदृष्टविशेषणसाधनत्वरूपसंस्कार्यत्वमेव अत्र साध्यत्वम्। श्रुतिचोदित अवहनन संस्कृतानामेव अत्र उपयोगः वर्तते। अवहननेन व्रीहीन् संस्कुर्यात् इति तस्यार्थः। एवञ्च अदृष्टविशेषे साधनत्वम् अनया रीत्या सिद्ध्यति। अदृष्टविशेषसाधनेन यत् संस्कार्यत्वं तद्रूपं साध्यत्वम् अत्र द्वितीयार्थः। एवं रीत्या समन्वयं कुर्वन्ति। व्रीहीन् अवहन्ति तत्रापि साध्यत्वं द्वितीयार्थः इति। साध्यत्वस्य द्वितीयार्थत्वे कर्मणि द्वितीया विभक्तिः सत्तून् जुहोति। तत्र सत्तून् इति कथं तत्र द्वितीयायाः प्रसक्तिः प्रवृत्तिः? कुतः? सत्तूनां भूतभाव्युपयोगाभावेन अदृष्टविशेषसाधनत्वरूप संस्कार्यात्मक साध्यत्वं न संभवति। अतः साध्यत्व असंभवेन व्यत्ययो बहुलम् इति वचनात् तृतीयार्धे द्वितीया। यदि साध्यत्वं तर्हि कर्मणि द्वितीया, साध्यत्वं द्वितीयार्थः, परन्तु अत्र तथा न संभवति। अतः व्यत्ययो बहुलं तृतीयार्थे द्वितीया। को वार्थः? सत्तुभिः भावयेत् इत्यर्थः। एवं रीत्या प्रतिपादयन्ति उपपादयन्ति मीमांसकाः। प्रकृते सत्तुभिः इत्यस्य स्थाने सत्तून् सत्तून् जुहोति द्वितीयान्तः प्रयुक्तः। द्वितीयायाः करणत्वे लक्षणा इति मीमांसकानाम् आशयः। वस्तुतस्तु विभक्तौ न लक्षणा इति वृद्धव्यवहारः वर्तते। अतः अत्र करणत्वे लक्षणा इति वचनं नोचितम्। करणत्वे लक्षणा इति वक्तुं नैव शक्यते। साध्यत्वं द्वितीयार्थः इति किल मीमांसकानां मतं। तेषाम् अयमाशयः। किमिति? वेदे अर्थात् मंजूषाकारः मीमांसकानाम् आशयं प्रतिपादयति। मीमांसकाः एवम् अभिप्रयन्ति
इति स्वानुकूलतया प्रतिपादयति, स्वमतानुकूलतया। कथं? वेदे साध्यत्वं द्वितीयार्थः इत्युक्तं, वेदे कर्मत्वशक्तिः अदृष्टविशेषसाधनत्वरूप संस्कार्यत्व समानाधिकरणैव। एतावता साध्यत्वस्य द्वितीयार्थत्वम् इति। साध्यत्वं द्वितीयार्थः इत्युक्तौ एवं रीत्या उपपादनीयं, तत्र विप्रतिपत्तिः नास्ति। एवं रीत्या उपपादने साध्यत्वस्य द्वितीयार्थत्वे विप्रतिपत्तिः नास्ति। कुत्र विप्रतिपत्तिः वर्तते? करणत्वे लक्षणा इत्युक्तं, परन्तु तत्तु नोचितं। सत्तून् तत्र द्वितीया विभक्तिः कथम् इत्युक्तौ व्यत्यये बहुलम् इति वचनात् तृतीयार्धे द्वितीया विभक्तिः। अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् अकथितञ्च इति सूत्रस्य अर्थः। अकथितम् अविवक्षितम् इति। दुहादीनां व्यापारद्वयार्थकत्वं वा एकव्यापारार्थकत्वं वा इति तत्र विशेषः वर्तते। यदि व्यापारद्वयार्थकत्वं तर्हि कर्तुरीप्सिततमं कर्म तेनैव सूत्रेण कर्मत्वं सिद्ध्यति। गां पयः दोग्धि उभयोरपि। एकव्यापारार्थकत्वे तदानीं गवादीनां गोः पयः दोग्धि अपादानत्वम् अपादानत्व अविवक्षायां तत्र कर्मत्व संपादनाय अकथितञ्च इति सूत्रम् आवश्यकम्। भाष्ये दुः याच् ऋध् प्रच् भिच् भिक्षु चि ब्रु शास् इति एवं रीत्या अष्टौ धातवः परिगणिताः। अपादानत्वं, संप्रदानत्वं, अधिकरणत्वं एतेषाम् अविवक्षायां कारकं कर्मसंज्ञं भवति इति। अष्टौ धातवः परिगणिताः। अतएव नटस्य शृणोति अयं धातुः तत्र नैव परिगणितः, अतः एतस्य व्यावृत्तिः भवति। अकथितञ्च सूत्रभाष्ये उपयोगनिमित्तमपूर्वम् इत्यनेन अकथितशब्दस्य अर्थः तत्र उपपादितः। उपयोगशब्दः कर्तुरीप्सिततमं कर्म इति सूत्रविहितमुख्य कर्मपरः। उपयोगस्य निमित्तम् उपयोगनिमित्तम् इति। उपयुज्यते असौ उपयोगः। अयम् उपयोगशब्दः कर्मघयन्तः। कर्मसंज्ञापेक्षया याः संज्ञाः पूर्वाः तासां विधिविषयाभावे कर्मसंज्ञा प्रवर्तते इति प्रागुक्तभाष्यवचनस्य अर्थः। ताः संज्ञाः अपादानसंज्ञा, संप्रदानसंज्ञा, अधिकरणसंज्ञा। अत्र अकथितञ्च अकथितशब्दः असंकीर्तितपरः। कुतः एवमुच्यते? अकथितशब्देन अप्राधान्यमपि स्वीकर्तुं शक्येत, परन्तु अत्र असंकीर्तितपरः न तु अप्रधानपरः प्रकृते अकथितशब्दः। एवञ्च सम्प्रदानादीनाम् अविवक्षायाम् अथवा सर्वदा तदप्राप्तिः। संप्रदानत्वं वा अपादानत्वं वा अधिकरणत्वं वा तस्य प्रसक्तिरेव नास्ति। यदि प्रसक्तिः तस्य अविवक्षा इति द्विधा अत्र व्यवस्था वर्तते। तदानीम् अनेन सूत्रेण अकथितञ्च कर्मसंज्ञा। यथा गोः पयः दोग्धि, अत्र दुधात्वर्थः कः इति आलोचनीयम्। व्यापारद्वयार्थकत्वं वा
ఏకవ్యాపారార్థకత్వం వా ఇది ప్రశ్నः యది వ్యాపారద్వయార్థకత్వం తర్హి కర్తురీప్సితతమం కర్మ తర్హి తేనైవ సిద్ధ్యతి. అత్ర విభాగరూప ఫలాశ్రయత్వేన పయసః కర్తురీప్సితతమం కర్మ ఇది కర్మ సంజ్ఞా. అత్ర విభాగానుకూల వ్యాపారः దుః ధాత్వర్థः వ్యాపారద్వయార్థకత్వం నాస్తి. యది వ్యాపారద్వయార్థకత్వం తర్హి కర్తురీప్సితతమం కర్మ తత్ర చింతా విప్రతిపత్తిః నాస్తి. యదా విభాగానుకూల వ్యాపారः దుః ధాత్వర్థः తజ్జన్యం యత్ఫలం విభాగः తదాశ్రయత్వేన పయసః కర్మత్వం భవతు. ఇదానీం పయః దోగ్ధి చైత్రీయ వ్యాపారాత్ ప్రాక్ పయోరూప ముఖ్య కర్మ సంబంధః కస్య వర్తతే గోః వర్తతే. అతః గోః అకథితం చ इति सूत्रेण कर्मत्वम् इति एवं रीत्या गां पयः दोग्धि पयसः कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मत्वम् गोः अकथितं च इति सूत्रेण कर्मत्वम् ब्रू शासि योगे मानवकं धर्मं ब्रूते तत्र तद्धात्वर्थ व्यापारोत्तरं यत् धर्मादि कर्तुरीप्सिततमं कर्म इति सूत्रविहित कर्मणा मानवकादिना संबद्धं धर्मेण संबद्धः मानवकः तत् अकथित कर्म मानवकं मानवकस्य अकथित कर्मत्वं मानवकं धर्मं ब्रूते अकथितञ्च इति गां पयः दोग्धि गोः कर्मत्वं मानवकं धर्मं ब्रूते एतादृशस्थलेषु सर्वत्र अकथितञ्च इति सूत्रेण यत् कर्म विधीयते तत् गौणकर्म प्रधान व्यापार विशेषण फलाश्रयत्वं मुख्यकर्मत्वं तादृश प्राधान्य अनाश्रयत्वात् अकथितं कर्म यद्वर्तते अकथित कर्म यद्वर्तते तत् अप्रधान कर्म नाम गौण कर्म एवञ्च प्रधान कर्म भिन्नत्वं गौण कर्मत्वम् इति दुहादीनां व्यापारद्वयार्थकत्वे नाम विभागानुकूल व्यापारानुकूल व्यापारः तदानीं कर्तुरीप्सिततमं कर्म इति सूत्रेणैव उभयोरपि कर्मसंज्ञा व्यापारद्वयार्थकत्वे प्रधाने कर्मणि गवादौ लकारः गोः अपि कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा अतः गोः प्रधानकर्मत्वं तस्मिन् कर्मणि अर्थात् गवि लकारः गौः दुह्यते एकव्यापारार्थकत्वे प्रधानकर्म भिन्नत्वमेव गौणकर्मत्वम् अप्रधाने कर्मणि लकारः अप्रधानं कर्म गौः प्रधान तत्र व्यापारद्वयार्थकत्वे गवि कर्मणि लकारः अकथितञ्च इति सूत्रेण कर्मसंज्ञायामपि अप्रधाने कर्मणि गवि लकारः अत एव किमुक्तम् अप्रधाने दुहादीनां इत्युक्तम् एवञ्च अप्रधाने कर्मणि लादि व्यवस्था इति दुहेः गां दोग्धि पयः इत्युदाहरणं द्रवद्रव्य विभागानुकूल व्यापारः दुहेरर्थः गोः अपादानत्वम् अपादानत्व अविवक्षायाम् अनेन कर्मसंज्ञा अप्रधाने दुहादीनाम् इति गौणे कर्मणि गवादौ लादयः पूर्वमेदुक्तं तदेव उपपाद्यते यदा व्यापारद्वयार्थकत्वं कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा एवञ्च
यदा कर्तुरिति सूत्रेण कर्मसंज्ञा तदानीं प्रधानकर्मण्याख्येये लादीनाहुः द्विकर्मणां मुख्ये कर्मणि गवादौ लादयः उभयधापि गव्येव कर्मणि लादयः तत्र विप्रतिपत्तिः नास्ति। बलिं याचते वसुधां स्वामिनिरूपित स्वत्व निवृत्ति स्वनिरूपित स्वत्वोत्पत्ति उभयानुकूलः व्यापारः स च कीदृशः दीयताम् इति शब्दप्रयोगात्मकः। दिदापैषा चेष्टादि व्यंजकः अयं व्यापारः। बलिं याचते वसुधां तत्र कर्मसंज्ञापेक्षया अपादानसंज्ञायाः कस्यापि प्राप्तिः नास्ति। अतः अप्राप्तावपि अकथितञ्च इति सूत्रेण कर्मसंज्ञा भवति। यदा प्राप्तिः अविवक्षा अप्राप्तावपि अकथितञ्च इति। अतएव भाष्ये किमुक्तं याचनामात्रात् अपायाभावेन न बलेः याचते वसुधां। तत्र बलेः याचते वसुधाम् अपादानत्वं तत्र नास्ति इति। अतः पूर्वतनसंज्ञायाः अप्राप्तिः। स्वोद्देश्यक दानेच्छा याचनम् इति भट्टाचार्यैरुक्तं व्युत्पत्तिवादे। तत्तु नोचितम् इति स्वाशयं प्रकटयति मञ्जूषाकारः। कथं पुत्रार्थं कन्यां याचते इति प्रयोगस्य अनुपपत्तिः। कन्यां याचते कः याचते? पिता। पुत्रमुद्दिश्य पिता कन्यां याचते। प्रतिगृहीता स्वशब्दग्राह्यः। अत्र पुत्रार्थं कन्यां याचते अर्थात स्वार्थं नैव याचते परन्तु गां याचते। मां प्रति गौः देयः इति स्वसंप्रदानक दानेच्छावति फल अलाभशङ्कया मह्यं देहि इति प्रश्नकरणेपि मह्यं देहि इत्युक्तावपि फलं नोदेति। अतः नैव पृच्छति। अवदत्यपि स्वोद्देश्यकदानेच्छा तत्र वर्तते। तदानीं विप्रं गां याचते इति प्रयोगापत्तिः। भट्टाचार्यैः किमुक्तं? स्वोद्देश्यकदानेच्छा याचनमित्युक्तम्। अत्र स्वसंप्रदानकदानेच्छा वर्तते। तदानीं विप्रं गां याचते इति प्रयोगापत्तिः स्यात्। याचेः अर्थान्तरमपि वर्तते। अविनीतं विनयं याचते। स्वीकारानुकूलः व्यापारः याचेरर्थः। स्वीकारः नाम इदमवश्यं करिष्यामि इति अभिलापजनकः ज्ञानविशेषः। फलतावच्छेदकसम्बन्धः विषयत्वम्। अत्रापि अपादानादिपूर्वविषयः नास्ति। अपादानत्वं वा संप्रदानत्वं वा किमपि न प्रवर्तते। तथापि अकथितञ्च इति सूत्रेण कर्मसंज्ञा। रुधेः अर्थः उच्यते। व्रजमवरुणद्धिगाम् निर्गमन प्रतिबंधद्वारा व्रजाधिकरणक चरस्थित्यनुकूलः व्यापारः। अयं रुधेः अर्थः। व्रजे गौः तिष्ठति तत्र तां निर्गमन प्रतिबंधेन चिरं स्थापयति इति संप्रत्ययात्
चिरस्थित्यनुकूलः व्यापारः रुधेः अर्थः। अन्यत्र अवरोधार्थकत्वेपि प्रकृते मुक्तार्थे एव इदं व्रजम् अवरुणद्धि। एतत् उदाहरणं। व्रजस्य अधिकरणत्वम् अधिकरणत्व अविवक्षायाम् अकथितञ्च अनेन सूत्रेण कर्मसंज्ञा। अत्र कर्मणा सम्बन्धः। व्रजे चिरं स्थापयति इति व्यापारः अत्र कः? चिरस्थित्यनुकूलः व्यापारः। व्यापारात् प्राक् व्रजस्य गवा सम्बन्धः अस्ति वा न वा? अस्ति। गौः तत्रैव वर्तते। अतः तत्र लक्षणसमन्वयः। मानवकं पन्थानं पृच्छति। पृच्छेः उदाहरणं। धातोः कः अर्थः? जिज्ञासा विषय अर्थज्ञानानुकूलः। केन पथा गन्तव्यम् इति अभिलापादिरूपः। जिज्ञासा विषय अर्थज्ञानानुकूल केन पथा गन्तव्यम् इति अभिलापादिरूपः व्यापारः पृच्छेः अर्थः। विषयता संबंधेन ज्ञानाश्रयत्वात् पथः कर्तुरीप्सिततमं कर्म इति कर्मसंज्ञा। तेन योगः मानवकस्य। अत्र असंप्रदानत्वं वा अपादानत्वं वा किमपि न प्राप्नोति। अप्राप्तावपि अनेन सूत्रेण कर्मसंज्ञा। समवाय संबंधेन ज्ञानाश्रयत्वं मानवकस्य। ज्ञानाश्रयः मानवकः केन संबंधेन? समवाय संबंधेन। अत्र प्रश्नादेव अपायः न भवति। न प्रश्नादेव अपायः। पृष्टोऽसौ यदि आचष्टे तदा अपायेन युज्यते इति भाष्यम्। अतः पूर्वतन संज्ञायाः अर्थात् संप्रदानादि संज्ञायाः प्राप्तिः अत्र नास्ति। तथापि अकथितञ्च कर्मसंज्ञा। चिञ् धातुः वृक्षम् अवचिनोति फलानि। वृक्षम् अवचिनोति। अत्र वृक्षात् विभागपूर्वकम् आदानं चिञ् धातोः अर्थः। धात्वर्थव्यापारात् प्राक् कर्मणा वृक्षस्य कर्म फलं फलरूपकर्मणा वृक्षस्य सम्बन्धः अस्ति। अतः वृक्षस्य अकथितञ्च कर्मसंज्ञा। अत्र अवधित्वं नैव विवक्ष्यते। अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं भवति। ततः मानवकं धर्मं ब्रूते अथवा मानवकं धर्मं शास्ति। अत्र ब्रूते अथवा शास्ति विषयतया ज्ञानानुकूल शब्दप्रयोगरूपः व्यापारः ब्रूयि धातोः अर्थः। एवं शासेः स च व्यापारः कीदृशः? धर्मं कुरु मानवकं धर्मं ब्रूते धर्मम् आचर इत्यादि विधिघटित उपदेशरूपः शब्दप्रयोगः। विषयता संबंधेन ज्ञानाश्रयः धर्मः। तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा। धर्मेण मानवकस्य अभिप्रीयमानत्वात् संप्रदानत्वं प्राप्नोति। तस्याः संप्रदानसंज्ञायाः अविवक्षायाम् अनेन सूत्रेण कर्मसंज्ञा। ब्रुविशासोः योगे पूर्वविधि विषय अप्राप्ति योगे न अनेन सूत्रेण कर्मत्वम् अनभिधानात्। अयं विशेषः। तेन मानवकाय धर्मोपदेशकाले
शूद्रेणापि श्रवणे शूद्रं धर्मं ब्रूते इत्यादि प्रयोगाः न भवन्ति। पूर्वं किमुक्तं? पूर्वविधि विषय अप्राप्ति योग्ये विषये न अनेन कर्मत्वम् अनभिधानात् इति किल पूर्वमुक्तं। ब्रुविशासोः योगे पूर्वविधि विषय अप्राप्ति योग्ये न अनेन सूत्रेण कर्मत्वम् अनभिधानात् इति पूर्वं प्रतिपादितं। तत्र अनभिधानात् इत्युक्तम्। अनभिधानञ्च शिष्टलोकस्य बोधाभावरूपम् इति तदस्य तदस्मिन् इति सूत्रे भाष्ये स्पष्टम्। तत्र तेन सूत्रेण किं विधीयते? अस्य अस्मिन् इत्यर्थे प्रथमान्तात् च प्रत्ययः विधीयते। प्राकारः आसाम् इष्टकानां स्यात् प्राकारीयाः, प्राकारः अस्मिन् देशे स्यात् प्राकारीयः देशः इति उदाहरणं तत्र प्रदर्शितम्। तत्र प्राकारे देवदत्तस्य प्राकारे नगरस्य तत्र छप्रत्ययमाशङ्क्य उक्तम् इति करणः क्रियते। ततश्चेत् विवक्षा भवति। विवक्षा च द्वयी, अस्त्येव प्रायोक्त्री विवक्षा, अस्त्येव लौकिकी इति एवं रीत्या तत्र भाष्यं प्रवृत्तम्। तत्र भाष्यव्याख्याने कैयटेन उक्तं मृदून् भाष्ये प्रायोक्त्री विवक्षा इति भाष्ये उक्तं। तत्र किमुक्तं? प्रयोक्ता हि मृद्व्या स्निग्धया श्लक्ष्णया जिह्वया मृदून् स्निग्धान् शब्दान् प्रयुङ्क्ते इत्युक्तं भाष्ये। तद्व्याख्याने मृदून् अपभ्रंशान् इत्यर्थः इति कैयटेन व्याख्यातम्। अतः प्रायोक्त्री या विवक्षा वर्तते तत्र अपभ्रंश शब्द प्रयोगः वर्तते। अतः प्रायोक्त्री विवक्षा नैव आश्रीयते। अयं विषयः भाष्ये यः विषयः उक्तः अयं विषयः मञ्जूषायामपि प्रस्तुतः। प्रायोक्त्री लौकिकी चेति विवक्षा द्विधा वर्तते इति। प्रयोक्तृशब्देन व्यवहारार्थं प्रयोगकर्तारः, ते च अपभ्रंशान् शब्दान् प्रयुञ्जते। अतः तद्विवक्षा शास्त्रप्रवृत्तौ नियामिका न भवति। लौकिकी इत्युक्तं किल, लोकशब्देन शिष्टलोकः। यत्रार्थे यं शब्दं धर्मबुद्ध्या शिष्टबोधनाय प्रयोक्तुमिच्छति तद्विवक्षा शास्त्रप्रवृत्तौ प्रयोजिका इति तदस्येति सूत्रभाष्यस्य अर्थः इति कैयटेन स्पष्टीकृतम्। शिष्टाः शब्दतत्त्वविदः इति पृषोदरादिसूत्रे భాష్యే స్పష్టం. శిష్టాహ అన్నప్పుడు అక్కడ చిన్న పై ముందు చెప్పింది ఎడిటింగ్లో చేయవలసింది. ఏతస్మిన్ ఆర్యావర్త నివాసే ఏ బ్రాహ్మణాః కుంభీధాన్యాః అలోలుపాః అగృహ్యమాన కారణాః కించిదంతరేణ కస్యాశ్చిత్ విద్యాయాః పారగాః శిష్టాః इति तत्र प्रतिपादितं वर्तते. अकथितं चेत् सूत्रं यद्यपि कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् इति सूत्राभ्यां गतार्थं तथापि कर्मणः शेषत्वेन विवक्षायां षष्ठी प्राप्नोति तां
బాధితుం ఇదం సూత్రం అతః అకథిత కర్మస్థలే సంబంధమాత్రం ద్వితీయార్థః ఇది దీక్షితాదీనాం ఆశయః. ఏవం వ్యాఖ్యానం కుర్వంతి తే. పరంతు కర్తురీప్సితతమం కర్మ తథాయుక్తం చానీప్సితం ఇది ఆద్యం సూత్రద్వయమేవ శక్యార్థబోధకం అకథితం చ ఇత్యాదీని లాక్షణికానుశాసనాని ఇది ఏవం రీత్యా ప్రాచీనాః అభిప్రయంతి. శేఖరకారస్య మంజూషాకారస్య ఆశయస్తు అన్యథా వర్తతే. యథా కర్తురీప్సితతమం కర్మ తత్ర యాదృశీ వ్యవస్థా వర్తతే అకథితం చ ఇతి సూత్రేపి తాదృశీ వ్యవస్థ. అర్థాత్ తత్రాపి కర్మత్వాది శక్తిమత్వేనైవ ద్వితీయయా బోధః. అకథితం చ ఇతి సూత్రశేషే భాష్యే అనేనైవ సూత్రేణ ఆద్య సూత్రద్వయ ఉదాహరణేషు కర్మత్వ సిద్ధేః కర్తురీప్సితతమం కర్మ తథాయుక్తం సూత్రద్వయం వ్యర్థం కిల ఇది శంకా కృత. ఏతేన కర్మ సంజ్ఞా సర్వా సిద్ధా భవతి అకథితేన తత్ర ఈప్సితస్య కిం స్యాత్ ప్రయోజనం కర్మ సంజ్ఞాయాః ఇతి. ఏవం ఆక్షిప్య తదనంతరం ఏవం సతి అకథితం చ ఇతి సూత్రమేవ స్యాత్ ఇదానీం సూత్రద్వయం నాస్తి తర్హి వారణార్థానామితి సూత్రస్య అనవకాశత్వేన మానవకాదపి పంచమీ స్యాత్ ఇత్యభిప్రాయేణ సమాహితం భాష్యే. వారణార్థానామితి అపాదాన సంజ్ఞా విధాయకం సూత్రం. అకథితం కర్మ ఇది ఏతదేవ వర్తతే. ఏతత్ సూత్రమేవ వర్తతే తర్హి తస్య వారణార్థక ధాతు భిన్న స్థలే సావకాశత్వం తస్య సూత్రస్య. వారణార్థానామిత్యస్య వారయతి మాత్ర విషయకత్వం అతః నిరవకాశత్వం. ఏవం సతి అగ్నేర్మాణవకం వారయతి తత్ర అగ్నిమానవకయోః ఉభయోరపి ఈప్సితత్వేన పరమపి కర్మత్వం బాధిత్వా ఉభయోరపి అపాదానత్వం స్యాత్. తథా సతి మానవకాత్ ద్వితీయా న సిద్ధ్యేత్. అయం దోషః. తద్వారణాయ కర్తురీప్సితతమం కర్మ ఇది సూత్రం అవశ్యం ఆరంభణీయం. కర్మత్వ అపాదానత్వయోః అనయా రీత్యా విషయ విభాగः సిద్ధ్యతి. కర్తురీప్సితతమం కర్మ తథాయుక్తం చానీప్సితం అకథితం చ త్రయమపి శక్తిగ్రాహకమేవ. త్రిషు శక్తిగ్రాహకత్వం తథా అధిశీంస్థాసాం కర్మ ఉపాన్ వధ్యాంగ్ వశః అభినివిశశ్చ దివః కర్మ చ ఏవం క్రుధద్రుహోరుపసృష్టయోః కర్మ ఇది సూత్రాణమపి శక్తిగ్రాహకత్వం లాక్షణికానుశాసనత్వం ఇది కేచన వదంతి. తత్తు నోచితం. వైకుంఠమధితిష్టతి తత్ర ద్వితీయాయాః కర్మత్వ శక్తిమత్వేనైవ బోధః. అధిశీంస్థాసాం కర్మ తత్ర ఆధారోధికరణం ఇది సూత్రాత్ ఆధారः ఇత్యనువర్తతే. ఆధారస్య కర్మత్వ శక్తిమత్వేనైవ తత్ర బోధः నతు ఆధారత్వాదినా. అధికరణస్య తత్ర విధీయతే ద్వితీయా విభక్తిః. పరంతు తత్ర అధికరణస్య తత్ర కర్మ సంజ్ఞా విధీయతే కర్మణి ద్వితీయా. పరంతు తత్ర ఆధారత్వేన బోధः న కింటు కర్మత్వ శక్తిమత్వేనైవ బోధः. ఏవంచ
కర్మ సంజ్ఞా విధాయకాని యావంతి సూత్రాని వర్తంతే తత్ర సర్వత్ర కర్మత్వ శక్తిమదర్థబోధకత్వం ఇది అవశ్యం అంగీకార్యం. అతః అకథితంచ ఇత్యాదిషు అర్థాత్ క్వచిత్ సంబంధార్థకత్వం ఇది ప్రాచీనైరుక్తం తత్తు నోచితం సర్వత్ర కర్మత్వ శక్తిమాన్ అర్థః.